తులసి కవచ పారాయణము ఈ పారాయణాన్ని సూర్యోదయానికి ముందే తూర్పు ముఖంగా కూర్చుని తులసి వనంలో కానీ తులసి చెట్టు వద్ద గాని పూజ చేసి తులసి కవచాన్ని అంతరాయం లేకుండా నూట ఎనిమిది సార్లు ఒక మండలం రోజులు అంటే నలభై ఒక రోజులు చేయాలి దీనివలన జనవస్యం విద్యాభివృద్ధి దారిద్యం దుఃఖం నశించుట రాజ్యలాభం స్త్రీలకు సంతాన వృద్ధి సౌభాగ్య వృద్ధి కలుగుతాయి వివాహం కాని కన్యలకు వివాహ ప్రాప్తి లక్ష్మీ కటాక్షాన్ని ఆపేక్షించే వారికి ధనలాభం రుణ బాధాగ్రస్తులకు రుణ విమోచనము ఈ పారాయణం వలన సిద్ధిస్తుంది अस्य श्रीतुलसीकवचस्तोत्रमन्त्रस्य श्रीमहादेव ऋषिः अनुष्टुप्छन्दः श्रीतुलसीदेवतममीप्सितकामनासिद्धे जपे विनियोगः तुलसी श्रीमहादेवी पातु फालं पातु यशस्विनी दृशो मे पद्मनयना श्रीसखी श्रवणे मम कृणां पातु सुरन्धा मे मुखं चासुमुखी मम जिह्वां मे पातु शुभदा कण्ठं विद्यामयी मम स्कन्दे कल्हारिणी पातु ष्णुवल्लभा पुण्यदामे पातु मध्यं नाभीं सौभाग्यदायिनी कटिं कुण्डलिनी पातु गुरो नारदवन्दिता जननी जानुनी पातु जङ्गे सकलवन्दिता सङ्कटे विषमे दुर्गे भये वादे महाहवे नित्यम् त्रिसञ्जयोः पातु तुलसी सर्वतः सदा फलसृती इदि परमं गुह्यं गुह्यम् तुलस्याः कवचामृतम् मर्त्यानाममृतार्दाय भीतानामभयाय च क्षोणम् ध्यायिनाम् ज्ञानयोगकृत वस्य यवस्य कामानम् विद्यायै वेदवेदिनाम् द्रविणाय दरिद्राणाम् पापिनाम् पापशान्तये अन्नाय क्षुदितानम् च स्वर्गाय स्वर्गमिच्छताम् यशस्यं यशः कामानम् पुत्रदम् पुत्रकाङ्क्षिणाम् ष्टराज्यानामशान्ताशान्तये भक्त्यादम् विष्णुभक्तानम् विष्णु, विष्णु सर्वन्तरात्मनि जाप्यम् त्रिवर्गसिद्ध्यर्थम् गृहस्तेना विशेषतः उद्यन्तम् चण्डकिरणामुपस्ताया कृताज्ञलिः तुलसीकाननीतिष्ठा नासिनो वाजपेदितम् सर्वन्नामनवाप्नोति तदैवा मम सन्निधम् मम प्रियकरं सत्यं हरिभक्तिविवर्तनम् यस्याः स्मृता प्रजानारी तस्या अङ्गम् प्रमार्जयेत् पुत्रम् लभते दीर्घाजीवानम् चप्यरोगिणीम् वन्ध्यायामार्जयेदङ्गम् कृषै मन्त्रेण साधकः सापि संवत्सरादा गर्भम् दत्ते मनोहरम् अस्वर्दे राजवस्या ते जपे तज्ञेः पलाशमूले विद्याति ते ज्योत्यभिमुखी रवे कन्याति चण्डिकागेः शत्रुहं त्रैगृहे मम श्रीकामो विष्णुगेहे उद्याने श्रीवसा भवेत् किमित्रा बहुनोक्ते न शृणुसैन्ये स तत्त्वतः यं द्यायेतम् तम् प्राप्नोत्य संशयम् मम गेहे गतस्त्यन्तो तारकस्यावदेच्छया जपन् स्तोत्रम् च कवचम् तुलसी गतमानसः मण्डलात् हन्ता भविष्याति न संशयः